स्वागतं समेषां दर्शकानां। सुरभारती समुपासकेभ्यः दर्शकेभ्यः मकर संक्रांति, पोंगल, लोहड़ी, बिहु इत्यादि पर्वणाम् अनुषंगेण हार्दिक्यः शुभकामनाः। अहमस्मि रेखा, मया साकं विद्यते सत्यप्रिया। विशेषेण सूर्यस्य उत्तरायण संक्रमणस्य परिचायकं संक्रांति पर्व सर्वेषां कृते शुभतान्वितं भूयात् इति कामयेऽहम्। रेखे अपि श्रुतं पश्य सूर्यस्य श्रेमाणं यो न तन्द्रयते चरन् इति वचनम्। आम्, श्रुतं मया। सत्यप्रिये, सूर्यस्तु सततं परिश्रमस्य आदर्शः इव ख्यापयितुं शक्यते। रेखे, ईदृक् व्यवहारस्तु महतामेव। तैः यत्किमपि कार्यम् अङ्गीक्रियते तत् सर्वं पूर्णतः निभाल्यतेऽपि। आरभन्तेऽल्पमेवाज्ञाः कामं व्यग्रा भवन्ति च महारम्भाः कृतधियः तिष्ठन्ति च निराकुलाः। मूर्ख व्यक्ति छोटे छोटे कार्य करते हैं फिर भी उत्तेजित हो उठते हैं, वहीं बुद्धिमान व्यक्ति बड़े बड़े कार्य करते हुए भी शांतचित्त रहते हैं। The ignorant start only petty works and become agitated. The wise start great deeds with discretion and never get agitated. यथा महान् उपकारकः सूर्यः अद्य प्रभृति उत्तरायणं क्रमते, तथैव वयमपि क्रमामहे वार्ताज्ञानाय समुपकारिकाः प्रवाहि वार्ताः प्रति। स्वामी विवेकानन्दस्य 450-शततमीं जयन्तीम् उपलक्ष्य प्रधानमन्त्रिणा नरेन्द्रमोदिना दृश्यश्रव्यमाध्यमेन कन्याकुमार्यां रोहतके च समारोहस्य समुद्घाटनं विहितम्। प्रधानमन्त्रिणा नैतिकतायाः उत्तमचरित्रस्य च संवर्धनाय योजनानां समाह्वानं विहितम्। स्वामी विवेकानन्दस्य जयन्त्यवसरे 1,00,000 जनाः भिलाई दुर्गनगरयोः सूर्यनमस्कार कपालभात्यनुलोम विलोम शीर्षासनानि विधाय सानन्दं विवेकानन्दं स्मृतवन्तः। विश्वकीर्तिमानेऽस्मिन् 5,000 विद्यालयीय छात्राः अपि सम्मिलिताः अभूवन्। संयुक्तराज्यामेरिकायाः नवनिर्वाचित राष्ट्रपतिना डोनाल्ड ट्रम्पेण आहूत स्वीय प्रथम पत्रकार संबोधने समुद्घुष्टं यत् तदीय प्रशासनं साम्प्रतं प्रभूत वृत्त्यवसर सर्जकं सेत्स्यति। क्रिकेट क्रीडायाः त्रिष्वेव संस्करणेषु भारतीयदलनायकत्वेन विराट कोहली चितः। तेन पूर्वतन नायक महेन्द्र सिंह धोनी प्रदत्तानुभवोऽपि भृशं प्रशंसितः। आचार्याभिनवगुप्त सहस्राब्दि समारोहस्य अवसरे बेंगलुरुनगरे राष्ट्रीय विद्वत् संगमस्य आयोजनं जातम्। संगमेऽस्मिन् नैके विद्वांसः विश्वविद्यालयाश्च सम्मिलिताः अभूवन्। अवसरेऽस्मिन् मानव संसाधन विकास मन्त्रिणा प्रकाश जावडेकर वर्येण उक्तं यत् एतादृशायोजनैः अनुभवसमृद्धिरवाप्यते। सम्पूर्णानन्द संस्कृत विश्वविद्यालयस्य 34 दीक्षान्त समारोहः नातिचिरमेव समनुष्ठितः, यत्र विद्यावारिध्याद्युपाध्यर्चकाः विशेषेण सम्मानिताः। जापानस्य तोशिका लिडाका नाम्नी छात्रा 5 स्वर्णपदकोपलब्धिकारणात् विशेषेण सम्मानिता। अखिलेऽपि देशे उत्तरायणस्थ सूर्यमालक्ष्य मकर संक्रांति, बिहु, पोंगल इत्यादि पर्वणां समुत्साहः सर्वत्र दृष्टिपथम् आयाति। लक्षाधिक श्रद्धालुभिः अस्मिन् अवसरे गंगास्नानमपि सोत्साहं विधीयते। रेखे, संस्कृतस्य प्रासंगिकता काले काले वार्तामुखेन स्फुटीभवति। नूनं नात्र कापि संशीतिः। प्रासंगिकतामिमाम् अधिकृत्यैव अचिरमेव उडुप्पीनगर्यां संस्कृतभारत्या राष्ट्रियाधिवेशनमेकम् आयोजितम्। रेखे, उडुपीक्षेत्रं तु संस्कृताध्ययनस्य प्राचीनकेन्द्ररूपेण प्रख्यातम्। सत्यम्। एतदेव सर्वम् उडुपीगत संस्कृताधिवेशनसम्बद्धविवरणद्वारा जानीमः। राष्ट्रसेवन कार्यमेतद् देवपूजन कार्यमिव संस्कृताय कार्यकरणं नित्यजीवनभागभूतं च इत्यादि भावनानां सम्पोषकाः संस्कृतं मातरम् अनवरतं सेवमानाः समवेताः आसन्। कर्णाटकराज्यस्य उडुपीनगरे संस्कृतभारत्याः राष्ट्रियाधिवेशने विविध प्रान्तीयाः संस्कृतकार्यकर्तारः। अस्याधिवेशनस्य उद्घाटनं जनवरी मासस्य 6 दिवसे लोकसभाध्यक्षया श्रीमत्या सुमित्रा महाजनेन विहितम्। संस्कृतभाषा दिव्या गीर्वाण भारती, यस्याहि काव्यं मधुरं यस्मादपि सुभाषितम्।
जनवरी मासस्य 8मे दिनाङ्के अधिवेशनस्य समारोपकार्यक्रमः आसीत्, यस्मिन् अतिथिभूतः आसीत् भारत प्रशासनस्य मानव संसाधन विकास मन्त्री डॉक्टर प्रकाश जावडेकर वर्यः। सोऽपि संस्कृत महत्तां प्रतिपादयन् अब्रवीत् यत् संस्कृत एक मुख्य भाषा है। दुनिया के सैकड़ों विश्वविद्यालयों में संस्कृत अभिमान से पढ़ाई जा रही है और हमें अभिमान न हो ऐसी कोई जरूरत ही नहीं है। हमें तो पूरे अभिमान के साथ हम संस्कृत को पढ़ाएंगे, बढ़ाएंगे और लोकप्रिय भी करेंगे। संस्कृत भारती नाम्नी प्रसिद्धा संस्था नैक संस्कृत शिबिराणां माध्यमेन सम्पूर्णेऽपि विश्वे भाषाप्रचारं विदधाना वर्तते। जनाः मात्र 20 होरासु धाराप्रवाह संस्कृतं वक्तुं समर्थाः भवन्ति। साम्प्रतं 14 देशेषु संस्कृत भारती कार्यं प्रवर्तते। कार्यकर्तॄणाम् उत्साहवर्धनाय अग्रिमकार्ययोजना प्रचारयोजनाः कल्पयितुं दायित्वपरिवर्तनार्थं च राष्ट्रियाधिवेशनं समनुष्ठीयते स्म। परम् ऐषमः क्रमे विशिष्टम् अधिवेशनम् आसीत्, यत्र विशेषेण विज्ञानप्रदर्शिनी, सांस्कृतिककार्यक्रमाः अपि समनुष्ठिताः। सर्वराज्येभ्यः विदेशेभ्यश्च अधिवेशनेऽस्मिन् उप-5,000 कार्यकर्तारः सोत्साहं भागं गृहीतवन्तः। वार्ताकक्षीय वृत्तं डीडी न्यूज़। अत्राधिवेशनं तु संस्कृतमयं संस्कृतानुरागिभिः परिप्लुतं च लक्षितम्। वस्तुतः संस्कृतज्ञानवैभवं जीवनदर्शनस्य समग्रतां प्रस्तौति। सत्यप्रिये संस्कृताश्रितं जीवनदर्शनं तु सार्वत्रिकमेव भाति मे। त्रिज्या प्रभागान्तर्गत संवादसरण्यामपि अस्मिन् क्रमे उपस्थिता रोमानिया देशस्य विदुषी फ्लोरिना डोब्रेब्रात् महोदया तावत् जीवनदर्शन भाषा संस्कृति विषयानेव विशदयति। Namaskar. Namaste. Namaskaraha. First of all, we would like to know how has Sanskrit fascinated you? Well, it's a long story. When it comes to Sanskrit, I think it's a long story for each and every one. As you probably know, Romania was a communist country before 1989. So after we have shaken off this regime, the notion of freedom started to get several shapes. And those shapes were, of course, for many of us, taken several aspects, so to say. Mircea Eliade, a well-known scholar of religions, well-known abroad, was the one who has fascinated us. Mircea Eliade was given the possibility to study Sanskrit in India back in 1928 when he has received a scholarship from the Maharaja of Kazim Bazad. So he has started learning language under the direction and the direct surveillance of Professor Surendranath Dasgupta. And he has spent 4 years in India, sometimes in Professor Dasgupta's house in Calcutta, and 1 year he has also chosen to retreat in the ashrams, in some ashram in Himalaya. So his writings definitely influenced so many of us, and we have kind of start to love India through his writings. What prompted you to pursue Sanskrit language in India? Sanskrit language in India was something that I thought at that time when I was very young, 21, 22, I thought to study Sanskrit in India, that would be the best thing to do. Of course, there would have been that possibility to study Sanskrit in other university in Europe, but I thought that coming to India, that would definitely give a better picture of what Sanskrit means. How close are Sanskrit and Romanian languages according to you? We are close in the sense that we share certain linguistical strata, in the sense that, well, Sanskrit, among Greek and Latin, Sanskrit as
It's an old language. Of course, it is a spoken language even nowadays. It is something which I always emphasize when it comes to introduce Sanskrit to my students, because they would everyone say, "Well, but it's a old language. It's a dead language." I said, "No. Sanskrit is very much spoken. There are journals written in Sanskrit. There are broadcasting in Sanskrit. So it's not at all that it's a dead language. On the contrary, it's very much a spoken and a live language. Not only a lingua franca of India, but it's also a hallmark of Indian identity. Romanian language is a part of the Romance languages. They are originated into Latin, the Latina Vulgara, not in the classical language of classical Latin. And so it's a part of the big Indo-European family of language. Yes, so in this connection we are a bit close, yes, a bit close, well, maybe not very close, but we are quite close. So how much the Romanian students are interested in learning Indian culture and especially Sanskrit language? Well, Romanian students are definitely interested in studying the Indian culture. Their approaches is twofold, so to say. One is the general approach. Everyone knows something about yoga, everyone knows something about Ayurveda, everyone knows something about Bollywood. And that will be one approach, but of course this is not the academic one. And the other one will be the other approach will be, of course, to seek as deeply as possible at the very beginning of things, to seek and find out the roots. Just to give you an example, what really warmed my heart when it came to Sanskrit studies and Indian culture, besides each and every Sanskrit term, when I came to know it more deeply and deeply, it really revealed so much of a wisdom and so much of depth. It's giving you a view and a whole view of the whole thing, which is a very good thing to do. Thank you so much. Namaskara. Namaskara, Dhanyavadaha, Punar Darshanaya, Cha Punar Milamaha. Punar Milamaha Cha, Dhanyavadaha. अद्य तु उत्सवः वर्तते। उत्सवो नाम स्वादुभोजनं, मिष्टान्नम्, आनन्दातिरेकश्च। कथं विस्मृतवती वस्त्रक्रयणयोगमत्र? कथं विस्मर्तुं शक्यते? महिलानां तु ईप्सिततमं वस्त्रक्रयणमेव। अपि जानाति वस्त्राणां कृते प्रयुक्तसंस्कृतशब्दावलीम्? आम्। अस्तु, साडी इत्यस्य कृते शाटिका, मफ्लर् इत्यस्य कृते गलबन्धा, ग्लव्स् इत्यस्य कृते ग्लव्स्। चिन्ता मास्तु, जानीमस्तावत् विविधवस्त्रनामानि संस्कृतशिक्षणमाध्यमेन। नमस्कारः। वार्तावल्याः संस्कृत शिक्षणक्रमे भवतां भवतीनां च हार्दं स्वागतम्। पूर्वतनकक्षायां वयं संस्कृतवाक्यानाम् अभ्यासं कृतवन्तः। अहं नेत्रद्वयेन पश्यामि, अहं करद्वयेन कार्यं करोमि, अहं चरणद्वयेन गच्छामि, अहं चरणद्वयेन गच्छामि। ओहो, एषः वानरः कुतः आगतवान्? आपणात्। एषः आपणात् आगच्छति। किं किम् आनीतवान्? वस्त्राणि। दर्शयतु। एषः वस्त्राणि आनीतवान्। ओहो, एषः पटकः, एषः पटकः। सम्यक्, समीचीनं। दुकूलम्, एतत् बहु शोभनम्। एषः चोलकः, एषः चोला, एषः सम्यक्। एतत् ऊर्णवस्त्रम्, एतत् शिरस्कम्, एतत् शिरस्कम्, एतत् शिरस्कम्। एतत् अन्तरीयम्, एतत् अन्तरीयम्। बहु सम्यक्। अन्यत् किम् अस्ति? पादान्तरीयम्, एतत् पादान्तरीयम्। ओहो, एतत् उपानत् द्वयम्। एषः गलबन्धः, एषः गलबन्धः। अहं गलबन्धं धारयामि। बहु सम्यक्। भवान् अत्र आगच्छतु। एषः संस्कारगुप्तः, एषः संस्कारगुप्तः गलबन्धं धारयति। बहु सम्यक्, गच्छतु। अन्यत् किम् अस्ति? ओह, करच्छदं, करच्छदद्वयं, करच्छदद्वयम्।
भवान् अत्र आगच्छतु, धरतु। एषा अरस्तु भट्टः करच्छदद्वयं हस्तद्वये धरति। बहु शोभनं, गच्छतु। अन्यत् किमस्ति? ओहो, शाटिका। एषः तु वानरः स्वकीयया वानर्या कृते शाटिकामपि आनीतवान्, शाटिकामपि आनीतवान्। बहु शोभनं, बहु शोभनम् एषा शाटिका। अन्यत् किमस्ति? राङ्कमम्। एतत् राङ्कमं वर्तते, राङ्कमम् अधुना धार्यते। सर्वं सम्यक्। भवतां तत्र स्यूतद्वयम्, अत्र स्यूते अस्मिन् किमपि नास्ति, अस्मिन्नपि नास्ति। बहु शोभनं, गच्छतु। वानरः अत्र उपानहो आनीतवान्, वानरः उपानहो आनीतवान्। भवान् अत्र आगच्छतु। एषः गणेशः किं धरति? शिरस्कं धरति। शिरस्कं कुत्र धरति? शीरे। शीर्षे। शिरस्कं शीर्षे धरति। भवतः नाम किं? मम नाम सूर्यप्रकाशः। सूर्यप्रकाशः। राङ्कवाय स्पृहयति, यतः शैत्यं वर्धते। स्वीकरोतु। धन्यवादः। गच्छतु। साम्प्रतम् एकं गीतं। वायुः शैत्यं वहति शनैः शनैः, वायुः शैत्यं वहति शनैः शनैः, पर्वतेषु हिमं च पतति शनैः शनैः, पर्वतेषु हिमं च वहति शनैः शनैः, चोलकं धरामः करच्छदे धरामः, चोलकं धरामः करच्छदे धरामः, शिरस्कं धरामः उपानहो धरामः, शिरस्कं धरामः उपानहौ धरामः, सूर्यस्य आतपः पतति शनैः शनैः, सूर्यस्य आतपः पतति शनैः शनैः, शरीरं शीतता स्पृशति शनैः शनैः, शरीरं शीतता स्पृशति शनैः शनैः। सम्प्रति सम्पन्ना इयं कक्षा। आगामी कक्षायां पुनः मेलिष्यामः। तावत्पर्यन्तं नमस्कारः। नमस्कारः। रेखे कथमिव वानरभूमिकाम् अनुसृत्यापि वस्त्राधारितशब्दावली सरलमाध्यमेन ज्ञातास्माभिः। भवन्ति एतादृशाः अभिनेतारोऽपि ये स्वाल्पभूमिकया एव दर्शकानां हृदयेषु चिरं प्रभावोत्पादकाः जीवमानाश्च लक्ष्यन्ते। तेषां कृते एव कल्पते अस्मदीयः न हि त्वं माम् इत्याख्यः उपप्रभागः, यत्र श्रद्धाञ्जलिः समर्प्यते अस्माभिः तत्तद् अविस्मरणीयाय कलाकाराय। चलचित्र जगति स्वीय विशिष्ट संवाद कौशलाय, विशिष्टाभिनय प्रावीण्याय, समग्रतः स्वीय द्वितीय शैली प्रख्यापनाय च नैकेषाम् अभिनेत्रीणां विशिष्टम् अस्तित्वं विख्यापितम् अवलोक्यते। परन्तु यस्मिन् ईदृश्यः सर्वाः अपि विलक्षण प्रतिभाः अकृत्रिमरूपेण विराजन्ते, तादृशेषु एव विलक्षणाभिनयकर्तृषु तेजस्वी, कान्तिमान्, उत्कृष्टतरश्च अभिनेता ओमपुरी सर्वदा स्मर्यमाणः, सदैव च स्मरिष्यमाणः स्थास्यति। क्षमा करें माई, बड़ी भूल हुई मुझसे। घर के अंदर चला आया। इतने मूर्ख ना होते तो लात जूता क्यों खाते। साधारणमेव भावपूर्णं मुखं, घनैव प्रकृष्टस्वरः, चरित्रानुसारी भंगिमा आदि विशिष्टश्च प्रख्यातः ओमपुरी। फट्टड़ हो जा थोड़ी खातर हजूर, मैं ता समुंदर पी के भी डकार ना मारा। ये ता गाली कुछ नहीं। साक्षात् अभिनय कौशलागारमेव चलचित्र जगति परिज्ञायते। प्रत्येकमपि वैविध्यमयं चरित्रं पूर्णतो जीवमानः सन् अभिनय स्वरूपस्य सर्वदा नवत्व संप्रदर्शकः ओमपुरी रंगमंचे, दूरदर्शने, बॉलीवुड, हॉलीवुड इत्याख्ये वैविध्यान्विते चलचित्र जगद्द्वये च स्वीय कुशलाभिनयद्वारा सर्वथा सर्वतश्च प्राशंस्यम् अधिगतवान्। The demon wolf is not evil unless the man he is bitten is evil. And it feels good to be wolf, doesn't it? चलचित्र जगति घासीराम कोतवाल इत्यस्मात् चलचित्रात् अभिनय जीवनारब्धकः ओमपुरी आक्रोश इत्याख्य चलचित्रद्वारा समेषाम् अभिज्ञाने समागतः।
ततस्तु असौ विषयान्तराधारित चलचित्राणाम् अथ च मुख्य विषयाश्रितानां प्रथित चलचित्राणां प्रसिद्धोऽभिनेता एव संवृत्तः। देख बाबू, जब किसी आदमी के साथ बेइंसाफी होती है ना, और होती चली जाती है, अकेले वो लड़ नहीं पाता, तब वो अपनी तरह के और लोगों को इकट्ठा कर लेता है, कभी मोहल्ले और शहर के नाम पर, कभी जाति या धर्म के नाम पर, देश के नाम पर, लेकिन उसकी लड़ाई होती उसी बेइंसाफी के खिलाफ है। हास्याभिनयः स्यात् अथवा साधारण जनसंपृक्त पीडान्विता भूमिका स्यात्, नकारात्मकाभिनयः स्यात्, भवेत् वा मुख्य चरित्राभिनयः। वस्तुतः सर्वविध चरित्रं स्वीया प्रतिमेन अभिनय कौशलेन अमर पदवीम् आसादकः ओमपुरी स्वीयाभिनय रिक्त माध्यमेन स्वीय प्रथित नाम द्वारा च अभिनय जगत सर्वदा समृद्धम उपकृतम च विधास्यति। बड़े भाई से क्षमा मांग, वरना धनुष बाण तेरे सीने को छिल्ली छिल्ली कर देगा। ओए, तेरे धनुष बाण की ये ले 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 भर, ले जा। धनुष तोड़ दिया, 30 रुपए का नुकसान कर दिया, 40 रुपए नाटक भी नहीं मिलेगा तूने। मैं नहीं करता नाटक वाटक, बाहर को जाओ तुम सब। ये सब क्या हो रहा है? भैया रोको इसे, भीम रोको इसे, दुर्योधन क्या नाम है यार तुम्हारा? अरे युधिष्ठिर यार, युधिष्ठिर रोको इसे, रोको। ओए गधे भीम, मैं वचन दे चुका हूँ, द्रौपदी को छूने से पहले मेरा सर फोड़ना होगा। ओमपुरी नामकोऽयं कान्तिमान् तारकः चलचित्र जगति सर्वदैव देदीप्यमानः सन् चलचित्र प्रेमी हृत्स्थले स्थास्यति। यथा अभिनेतारः, चलचित्रकाराः, गीतसङ्गीतकारादयश्च भवन्ति अविस्मरणीयाः, तथैव कानिचन विशिष्टानि गीतान्यपि विस्मारयितुं न शक्यन्ते। तर्हि संस्कृतानुवाद तत्पराः दर्शकाः न विस्मरन्तु भवन्तः अस्मदीयं स्पर्धा गीतमपि। पहला नशा पहला खुमार, नया प्यार है नया इंतजार, कर लूं मैं क्या अपना हाल, ऐ दिले बेकरार, मेरे दिले बेकरार, तू ही बता। सम्प्राप्ता इदानीं भवतां स्नेहसिक्तपत्राणां चर्चावेला। अस्माकं विशिष्टो दर्शकः राजस्थानतः ब्रूते यत् वार्तावल्याः अङ्काः प्रशंसनीयपदक्षेपरूपाः अतिवाह्लादकाश्च। युववर्गं यावत् सर्वतः संस्कृतप्रसाराय अद्वितीये च प्रकल्पेऽस्मिन् एवमेव विशिष्टगीतानुवादाः संस्कृतमादाय UPSC इत्यस्य परीक्षायां सर्वोच्चस्थानलब्धकस्य शशाङ्कत्रिपाठिनः इव विशेषसाक्षात्कारादयश्च नूनमेव संस्कृतसम्बन्धे नवीनां दृष्टिं विकासयन्तः वर्तन्ते। एवमेव स्नेहसिक्तपत्राणि प्रेषयन्तु भवन्तः। संक्रान्तिपर्वानुषङ्गेण मनोहारि भाङ्गडा नृत्यं तत् आधारित सङ्गीतं च आस्वादयन्तु। अस्मान् अनुज्ञापयन्तु च भवन्तु भवत्यः पुनर्मेलनाय। नमो नमः। बल्ले बल्ले हो शावा शावा, बल्ले बल्ले हो शावा शावा, बल्ले बल्ले हो शावा शावा, शावा शावा हो बल्ले बल्ले। बल्ले बल्ले त्वमिव शतशोललना, बल्ले बल्ले त्वमिव शतशोललना, शावा शावा त्वमिव शतशोललना, शावा शावा त्वमिव शतशोललना। अहमिव नो अहमिव न लभ्यते प्रेमी त्वमिव शतशोललना, त्वमिव शतशोललना, त्वमिव शतशोललना।
शाबा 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 हो बल्ले बल्ले शाबा शाबा हो बल्ले बल्ले हो बल्ले बल्ले इदं हृदयं विवशम् बल्ले बल्ले इदं हृदयं विवशं जट तरुणिमा रूप विमुग्धं हृदयमिदं विवशम् हृदयमिदं विवशं हृदयमिदं विवशं हृदयमिदं विवशं हृदयमिदं विवशं हृदयमिदं विवशं